भक्तिः नाम ब्रह्मणि अज्ञानस्य अनुपत्तिः। स्वप्रकाशरूपत्वात् ब्रह्मणः अज्ञानं तत्र भवितुं नार्हति इत्यर्थः। इदानीं तिरोधानानुपत्तिः अविद्यया ब्रह्म तिरोहितं भवति इत्युच्यते तैः। अत्र वदति अविद्यया प्रकाशैकस्वरूपं ब्रह्म तिरोहितम् इति भवता वक्तुं न शक्यते। तथा उच्यते चेत् ब्रह्मणः एव नाशः उक्तः स्यात्। कथम् इति चेत् प्रकाशतिरोधानं नाम प्रकाश उत्पत्ति प्रतिबन्धः उत विद्यमानस्य प्रकाशस्य नाशो वा। प्रकाश उत्पत्ति प्रतिबन्धः तिरोधानमिति वक्तुं न शक्यते। प्रकाशस्वरूपस्य ब्रह्मणः उत्पत्तिः भवता नाभ्युपगता। उत्पत्तिः अभ्युपगम्यते चेदेव प्रकाशोत्पत्ति प्रतिबन्धः इति वक्तुं शक्यते। विद्यमानस्य प्रकाशस्य नाशः इति चेत् ब्रह्मातिरिक्तस्य प्रकाशस्य भवता अनङ्गीकारात् ब्रह्मनाशे एव उक्तः स्यात् इति सारः। अत्र कश्चित् प्रश्नः क्रियते टीकायां। सिद्धान्तिनां पक्षेपि क्षेत्रज्ञानां जीवानां नित्यं स्फुरणं स्वीकृतम्। तेषामपि स्वरूपतिरोधानं विना देहात्मभ्रमः वक्तुं न शक्यते। स्वरूपस्फुरणं नित्य अनुकूलत्व एकत्व प्रत्यक्त्व विशिष्टतया स्वरूपस्य स्फुरणं तु सिद्धान्तिनां मते सर्वदा स्वीक्रियते। सर्वदा यदि स्वीक्रियते तर्हि देहात्मभ्रमः कथं भवति? प्रत्यक् अनुकूलः एकः इति सर्वदा स्फुरणं यदि भवति तर्हि अहं स्थूलः इति ज्ञानं कथं भवति? प्रत्यक्त्वेन अनुकूलत्वेन एकत्वेन ज्ञायमाने सति देहात्मभ्रमः कथं भवितुमर्हति चेत् तत्र उच्यते देहात्मभ्रमस्य स्वरूपस्फुरणं न विरोधि। प्रत्यक्त्वेन अनुकूलत्वेन एकत्वेन च स्फुरणं भवति चेदपि भ्रमः भवितुमर्हति। कथं? नित्यत्व अणुत्व निरवयवत्वादीनि सन्ति आत्मनि। ते धर्माः यदि स्फुरन्ति तदानीमेव देहात्मभ्रमः न भवति। देहे अनित्यत्व अणुत्वाभाव सावयवत्वादयः धर्माः सन्ति। नित्यत्वादयः यदा स्फुरन्ति तदानीं देहात्मभ्रमः न भवति। अतः स्वरूपस्फुरणस्य देहात्मभ्रमस्य च विरोधः नास्ति। नित्यत्वादयस्तावत् आगमगम्याः। तत्र स्वरूपस्फुरणे नान्तर्गच्छन्ति। तत्र पक्षद्वयं वर्तते। प्रत्यक्त्व अनुकूलत्व एकत्व विशिष्टतया आत्मा स्वप्रकाशः। तत्र किं भवति?
नित्यत्व अनुकूलत्व एकत्व विशिष्टः आत्मा स्वप्रकाशः इति यावत्। केचिदेवं वदन्ति आत्मा स्वप्रकाशः आत्मभास्याः एते प्रत्यक्त्व अनुकूलत्व एकत्वानि प्रत्यक्त्व अनुकूलत्व एकत्वानि आत्मभास्यानि। सः पक्षः धर्मिभास्यत्व पक्षः। अन्यः पक्षः वर्तते नित्यत्व अनुकूलत्व एकत्व नित्यत्व नास्ति प्रत्यक्त्व अनुकूलत्व एकत्व विशिष्टतया आत्मा स्वप्रकाशः। तर्हि किम् आयाति? विशिष्टः आत्मा स्वप्रकाशश्चेत् विशेषणान्यपि स्वप्रकाशान्येव इति तेषां पक्षः। अन्ये तु आत्मा स्वप्रकाशः तत्र वर्तमानाः एते त्रयो धर्माः धर्मिभास्याः इति पक्षद्वयमपि आचार्याणां ग्रन्थेषु वर्तते। वेदान्तदेशिकग्रन्थे तत्र स्पष्टता नास्ति इति अभिप्रायः। राशेत्रयसारे एषः अंशः विचारितः। विचारणकाले सा पङ्क्तिः द्विधा व्याख्याता। न्यायसिद्धान्तजने प्रत्यक्त्व अनुकूलत्व एकत्व विशिष्टतया तु स्वप्रकाशः इति अस्ति। तत्र व्याख्यानकाले उपनिषद्भाष्यकारैः धर्मिभास्यत्वपक्षः उक्तः इव भाति व्याख्याने। साक्षात् स्वामिनः इति आचार्याः ते गोपालदेशिकाः इति आचार्याः सन्ति। तेषां गौरवः तैस्तु धर्मिभास्यत्वपक्षः नाङ्गीकृतः। तैस्तु धर्मिभास्यत्वपक्षं विहाय स्वप्रकाशत्वपक्षः एव अङ्गीकृतः। अनन्तरं ये आचार्याः आगताः तैस्तु किं कृतम्? त्रिपुकुटस्वामिभिः पक्षद्वयमपि उपपादितं ग्रन्थे। प्रत्यक्त्वादीनां स्वयं प्रकाशत्ववादः इत्यत्र पक्षद्वयमपि उपपादितम्। अस्य पक्षस्य एव अभिप्रायः, तस्य पक्षस्य एव अभिप्रायः। परन्तु ततोपि अर्वाचीनः आचार्याः एवं ब्रुवन्ति स्म। उपनिषद्भाष्यकाराणां पक्षः एव उचितः। साक्षात् स्वामिनां पक्षः, साक्षात् स्वामिनः वेदान्तरामानुजमहादेशिकः, तेषां पक्षः उचितः नास्ति इति लिखन्ति स्म। तत्र प्रत्युत्तररूपेण अर्वाचीनः आचार्याः एवं लिखन्ति, तयोः विरोधः एव नास्ति, तयोः पक्षयोः विरोधः एव नास्ति। पक्षद्वयमपि स्वयं प्रकाशत्वे एव वर्तते। उपनिषद्भाष्यकारे धर्मभास्यत्वं तु नोक्तम्। तद्ग्रन्थस्य प्रत्यक्त्वादीनां स्वयं प्रकाशत्वे एव तात्पर्यम् इति लिखन्ति। परन्तु एतादृश पक्षद्वयमपि वर्तते। एतत् पक्षद्वयमपि कुत्र वर्तते इति चेत् अस्माकम् आचार्यपरम्परायामेव वर्तते। तथापि अभोगजमठसम्प्रदाये स्वामिपदाः आसन्। तैः रासेत्रयसरस्य व्याख्यानं कृतं। तद्व्याख्याने धर्मिभास्यत्वपक्षः उपनिषद्भाष्यकाले अङ्गीकृतः इति सूचितं वा न सूचितं वा, परन्तु साक्षात् स्वयंपक्षः युक्तः तैः खण्डितमस्ति। परन्तु एतत् पठनं पक्षद्वयमपि अस्मत् भाष्यपरम्परायामेव वर्तते। अतः प्रकृतं वदामः स्वरूपस्फुरणस्य देहात्मभ्रमस्य च विरोधः नास्ति। अतः अस्माकं पक्षे आत्मनाशः भवेत् इति आपत्तिः कर्तुं न शक्यते।
इतः परम् अन्यः कश्चित् प्रश्नः क्रियते। धर्मभूतज्ञानं भवता स्वीक्रियते, तस्य नित्यत्वं स्वीक्रियते, तिरोधानं च स्वीक्रियते, तत्कथम् इति शुद्धप्रकाशिकायां प्रश्नः कृतः। नित्ये वस्तुनि तिरोधानं भवतापि धर्मभूतज्ञाने स्वीकृतम्। तत्र उच्यते किल कर्मणा तिरोहितः इति प्रयोगः, अविद्यया तिरोहितः, कर्मणा तिरोहिते इति प्रयोगः अस्माकं सिद्धान्तेपि वर्तते। कर्मणा तिरोधानं नाम स्वरूपस्य नास्ति इति अस्माभिः उक्तं। तर्हि अवशिष्टं किमस्ति? धर्मभूतज्ञानस्य तिरोधानं। तर्हि धर्मभूतज्ञानस्य नित्यस्य स्वतः तिरोधानं भवतापि स्वीक्रियते इति प्रश्नः। तर्हि तु भङ्ग्यन्तरेण ज्ञाननाशः भवता अङ्गीकृतः भवति इति कश्चित् प्रश्नः। तत्र उच्यते अस्माकं पक्षे ज्ञानं द्रव्यम्, तस्य स्वरूप अतिरेकेण संकोचविकासात्मक अवस्थाद्वयं स्वीकृतम्। एवञ्च ज्ञानस्य तिरोधानं नाम ज्ञाननाशो न, ज्ञानस्य अवस्थाविशेषः, संकोचरूपः अवस्थाविशेषः। अतः अस्माकं पक्षे भवद्रीत्या निर्धर्मकत्वं ज्ञानस्य न स्वीकृतम्, अपि च ज्ञानस्य द्रव्यत्वं स्वीकृतमिति कृत्वा अवस्थाविशेषः स्वीकृतः। अस्माकं सिद्धान्ते द्रव्यस्य किं लक्षणं ज्ञायते? अवस्थाश्रया द्रव्यम्। अवस्थानाम् आगन्तुकापृथक्सिद्धधर्मोऽवस्थेति गीयते। आगन्तुकापृथक्सिद्धधर्मोऽवस्थेति गीयते। अपि च निर्विषया निराश्रया स्वयं प्रकाशेयम् अनुभूतिः स्वाश्रय दोषवशात् अनन्ताश्रयम् अनन्तविषयम् आत्मा अनुभवति इत्यत्र किमयं स्वाश्रय दोष परमार्थभूता उक्त अपरमार्थभूत इति विवेचनीयम्। अत्र स्वरूपानुपत्तिः अनुभूतिः निर्विषया निराश्रया स्वप्रकाश। निर्विषया निराश्रया स्वप्रकाशा इयम् अनुभूतिः। सा अनुभूतिः स्वाश्रय दोषवशात् अनन्ताश्रयम् अनन्तविषयम्। तत्र अनुभूतिः निराश्रया निर्विषया इत्युक्तम्। तस्य विषयः नास्ति, आश्रयः नास्ति इति। परन्तु इयम् अनुभूतिः स्वाश्रयदोषवशात् स्वाश्रितदोषवशात् अनन्ताश्रयम् नाम तस्य आश्रयः एव नास्ति, परन्तु अनुभूतिः बहु आश्रयविशिष्टा। देवदत्तः जानाति, यज्ञदत्तः जानाति, विष्णुमित्रः जानाति, सर्वत्र चैतन्यं किञ्चित् आश्रयकं ज्ञायते, अनन्ताश्रयम्। घटपटादिभेदेन अनन्तविषयकं च आत्मानम् अनुभवति। आत्मानम् अनुभवति इत्युक्तौ इदं चैतन्यं विषयविशिष्टम्, अनन्तविषयविशिष्टम्, अनन्त आश्रयकम्, अनन्तज्ञातृकम् इति वक्तुं शक्यते। अनन्त आश्रयकं च इदम् अनुभूयते इत्युक्तं। तत्र स्वारस्यमस्ति। अनुभूयते नाम अस्ति तु अन्यत् ज्ञानं नास्ति। इयमेव अद्वैतिनां रीतिः। तर्हि साक्षी इत्युच्यते। घटमहं जानामि इत्युच्यते। घटमहं जानामि इति अनन्तरम् अन्यत् ज्ञानमस्ति। एवमेव साक्षी चैतन्यम्। अनुव्यवसायस्थाने साक्षिचैतन्यं तत्र परिभाषायाम् उक्तमस्ति। तथा च अनन्तविषयकम् अनन्तज्ञातृकम् आत्मानम् अनुभवति इत्युक्तं किल। तत्र कारणं किमुक्तं? स्वाश्रयदोषवशात् इत्युक्तं। स दोषः कः? अविद्या। स दोषः परमार्थो वा न वा?
परमार्थः इति वक्तुं न शक्यते। अनुभूति व्यतिरिक्त परमार्थः पदार्थः भवतां पक्षे नास्ति। तथा सति अद्वैतं नास्ति। तथा सति अद्वैतं नास्ति। अपरमार्थः इत्युक्तौ अपरमार्थस्तु त्रिधा विभक्तः। दृष्टा, दृश्यः, दृशिः। दृष्टा, दृश्यः, दृशिः, ज्ञाता, ज्ञेयः, ज्ञानम् इति त्रिधा अपरमार्थः वक्तव्यः। दृशिः इति वक्तुं न शक्यते। दृशिस्वरूपभेदानभ्युपगमात्। दृशिस्वरूपे भेदः भवता नाङ्गीकृतः। अयं दोषः दृशिरूपः इत्युक्तौ अनुभूतिः दृशिरूपः। अन्या दृशिः भवता स्वीकृता चेत् दृशिद्वैविध्यम् आगतम्। अनुभूतिर्द्विविधा। दोषरूपा तद्भिन्ना च परमार्थभूता अपरमार्थभूता च इति द्वैविध्यं भवता वक्तव्यम्। तथा तु भवता न स्वीकृतम्। अनुभूतिर्द्विविधा इति भवता अङ्गीकृतं वा? दृश्यर्नाम अनुभूतिः। अनुभूतेर्द्वैविध्यं भवतां पक्षे नास्ति। एवं वदामः। तत्र दृशिः एकैव। दृशिद्वयं तु मया न स्वीक्रियते। अद्वैति वदति या दृशिः भ्रमाधिष्ठानभूता इत्युच्यते सैव दोषः इति मया उच्यते। विवर्ताधिष्ठानं सर्वस्य भ्रमस्य अधिष्ठानभूतं विशेष्यभूतं यद्वर्तते, अधिष्ठानभूतं यद्वर्तते तदेव दोषः इति मया उच्यते। तदेव अपरमार्थः इति उच्यते। इदानीम् अपरमार्थकोटिः प्रचलति। तदेव अपरमार्थः, तदेव अधिष्ठानं, तदेव दृशिः इत्युक्तौ तथा सति भवतां पक्षे माध्यमिक पक्ष अविशेषत्वम् अविशेषः स्यात्। माध्यमिकः सर्वशून्यवादी। भवान् तु सर्वं शून्यमिति न वदति। अधिष्ठानमात्रं सत्यम् इति वदति। अधिष्ठानमात्रं सत्यमिति भवतां पक्षे स्वीक्रियते। ज्ञायते वा? तर्हि भ्रमाधिष्ठानभूतायाः साक्षाद्दृशेः माध्यमिकपक्षप्रसङ्गेन अपरमार्थ्य अनभ्युपगमाच्च। अतः दृशिः एकैव वर्तते। सा दृशिः यदि अनुभूतिरूपा सा तु अपरमार्थः नास्ति। तद्भिन्ना दृशिः स्वीक्रियते चेत् दृशिद्वैविध्यं भवतां पक्षे नास्ति। अपरमार्थ अनन्तरं अतः एवं वदामः। अनन्तरम् एवं वदामः। मया साक्षाद्दृशिः, साक्षादिति पदं प्रयुक्तं तत्र। साक्षाद्दृशिः नाम निरवच्छिन्ना दृशिः। तत्र निरवच्छिन्ना दृशिस्तु परमार्थः। तस्य अपारमार्थ्यं वक्तुं न शक्यते। दृष्ट्ववच्छिन्नदृशिः स्वीकर्तव्यः। दृश्यावच्छिन्नदृशिः स्वीक्रियताम्। दृष्ट्ववच्छिन्नदृशिः, दृश्यावच्छिन्नदृशिः। इदानीं ज्ञायते वा? यथा वृत्त्यवच्छिन्नचैतन्यं, विषयावच्छिन्नचैतन्यम् इत्युच्यते किल, तदेव। तत्र परमात्रवच्छिन्नचैतन्यं, परमात्रवच्छिन्न अन्तःकरणावच्छिन्नचैतन्यं, दृश्यावच्छिन्नचैतन्यं, विषयावच्छिन्नचैतन्यं यदि स्वीक्रियते तदेव अपरमार्थः इत्युक्तौ तद् अपरमार्थः अनुपत्तिर्नास्ति। तदेव दोषः इत्युक्तौ तदेव काल्पनिकं वर्तते। तस्य मूलभूतदोषापेक्षा वर्तते। कल्पनायां सर्वत्रापि मूलभूतदोषापेक्षा वर्तते। ज्ञायते वा? दृष्टृदृश्ययोः तदवच्छिन्नायाश्च दृशेश्च। अत्र पङ्क्ति एवं वर्तते। दृष्टा, दृश्यम् अथवा
अपि च दृष्ट्रवच्छिन्नदृशिः दृश्यावच्छिन्नदृशिः इति चत्वारः विषयाः अत्र सङ्गृह्यन्ते च शब्दबलेन काल्पनिकत्वेन मूलदोषान्तरापेक्षया अनवस्था स्यात्। इदानीम् अविद्या विषये प्रश्नः। अविद्या दृष्टवच्छिन्नचैतन्यम् इत्युक्तौ इदं काल्पनिकं किल, तन्मूलभूता अन्य अविद्या अपेक्षिता। अथ एतत् परिजिहीर्षया परमार्थसति अनुभूतिरेव ब्रह्मरूपा दोषः। एतद् दोषपरिजिहीर्षया परमार्थसति अनुभूतिरेव ब्रह्मरूपा दोषः। दृशिरेव दोषः इति उच्यताम्, परमार्थः एव दोषः स्वीक्रियताम् इति चेत् तर्हि ब्रह्मैव चेत् दोषः। ब्रह्म परमार्थः, परमार्थशब्दः नित्यपुल्लिङ्गः, ब्रह्मशब्दः नित्यनपुंसकलिङ्गः। ब्रह्म परमार्थः, ब्रह्म परमार्थः, परमार्थभूतं ब्रह्म यदि दोषः भवति तर्हि प्रपञ्चदर्शनस्य मूलभूतदोषः कः? प्रपञ्चदर्शनस्य मूलभूतदोषः कः इति प्रश्ने ब्रह्म इति वक्तव्यम्। ब्रह्म इति वक्तव्यम्। तर्हि प्रपञ्चदर्शनस्य ब्रह्मैव मूलं भवति इति चेत् तर्हि अविद्यायाः किमर्थं कल्पना क्रियते? प्रपञ्चतुल्य, प्रपञ्चो मिथ्या, तादृशमिथ्याभूतदोषस्य अविद्यायाः किमर्थं कल्पना कर्तव्या? ब्रह्मैव दोषश्चेत् अविद्यायाः कल्पनैव नापेक्षिता स्यात्। अस्तु तथैव भवतु, ब्रह्मैव दोष इति यद्यहं वदामि तर्हि मम इदम् इष्टमेव। सर्वस्यापि जगतः दोषपरिकल्पितत्वं मया वक्तव्यं। तर्हि ब्रह्मैव यदि दोषः भवति तर्हि कानुपति इति चेत् तत्र वदति ब्रह्म यदि दोषः तर्हि ब्रह्म नित्यं भवति इति कृत्वा मोक्षः एव न भवति। दोषस्य सर्वदा सत्त्वात् मोक्षः एव न भवति। अद्वैतिनां पक्षे अविद्या अनादिः इति स्वीक्रियते। अविद्यायाः निरन्तरत्वं तु अनन्तत्वं तु न स्वीक्रियते। ब्रह्म तु अनन्तम्। ब्रह्मैव चेत् दोषः नित्यत्वेन तस्य अनिर्मोक्षस्य स्यात्। अतः ब्रह्म व्यतिरिक्तः पारमार्थिकः कश्चित् दोषः अङ्गीकर्तव्यः। नाङ्गीक्रियते चेत् भ्रान्तिः उपपादिता न भवति। अत्र श्रुतप्रकाशिका विस्तृता वर्तते। अयं विषयः सर्वोऽपि आरम्भणाधिकरणे भगवतैव उपादिश्यते। तथापि किञ्चित् सरलतया अहम् उपादयामि। इदानीम् अनवस्था उक्ता। द्रष्टृदृश्ययोः तदवच्छिन्नायाश्च दृशेः काल्पनिकत्वेन मूलदोषान्तरापेक्षया अनवस्था स्यात् इत्युक्तम्। तत्र वदति इयम् अनवस्था कथं परिहरणीया इति चेत् जीवाज्ञानवादी बीजाङ्कुरन्यायेन परिहारं कृतवान्। बीजाङ्कुरस्थले प्रवाहानादित्वं वर्तते। एकस्मात् बीजात् अङ्कुरः भवति, तस्मात् अङ्कुरात् अपरं बीजं भवति, तस्मात् बीजात् अपरः अङ्कुरः भवति। बीजाङ्कुरन्यायेन प्रवाहानादित्वं वर्तते। अविद्यया जीवः, जीवात् अविद्या। एवञ्च अनवस्था परिहारः तथा कृतः। प्रवाहानादित्वं जीवगत अविद्यायाः प्रवाहानादित्वं स्वीकृतं चेत् तर्हि किं भवति? एका अविद्या नास्ति। अविद्यातः जीवकल्पना, कल्पिते जीवे अन्य अविद्या तिष्ठति इति प्रवाहानादित्वं स्वीकृतम्। ब्रह्माज्ञानवादी वदति अविद्या स्वरूपतः अनादिः। अतः तत्र अनवस्था नास्ति, अन्यापेक्षा नास्ति। पक्षद्वयेपि दुर्घटत्वम् आश्रित्य समाधानं विहितम्।
तत्र अविद्यायाः दुर्घटत्वं भूषणं न तु दूषणम् इति। दुर्घटत्वम् अविद्यायाः भूषणं नाम अविद्याविषये बहवः प्रश्नाः क्रियन्ते। अविद्याविषये बहवः प्रश्नाः क्रियन्ते। इदं कथं सम्भवति, इदं कथं सम्भवति इति प्रश्नाः क्रियन्ते। एवं प्रश्नाः क्रियन्ते किल, तद् अविद्यायाः भूषणं वर्तते। कुतः? अत एव अविद्या इत्युच्यते। एतादृशकल्पनायाः मूलभूतं भवति अविद्यात्मकं वस्तु। तत् प्रश्नः एवं भवेयुरेव। कथम् इति चेत् प्रासादनिगरणादिवत् अनुपन्नतैकवेषाः महान् प्रासादः। तं प्रासादं कश्चित् मायिकः पुरुषः तत्र गृह्णाति। एवमेव निगरणं नाम किं भवति, तदेव स्वीकरोति, अनन्तरम् उद्गिरति। इदं कथं सम्भवति? अस्य हास्यम् अतिस्वल्पम्। तत् कथं सम्भवति इति प्रश्नाः अस्माभिः कर्तव्याः एव क्रियन्ते, उत्तरं तु नागच्छति। तद्वत् प्रासादनिगरणादिवत् अनुपन्नतैकवेषा विद्या इति वदन्ति ते। नाम दुर्घटत्वं नाम उपपत्तिनिरपेक्षत्वं। दुर्घटत्वं नाम उपपत्तिनिरपेक्षत्वं। तद् अविद्यायाः भूषणं न तु दूषणम् इति। एतत् सर्वं तत्र भगवतैव आरम्भादिकरणे निरदिश्यते। तत्र एकः श्लोकः तत्त्वसारस्य स्वरूपानादित्व स्वपरघटने दुर्घटनता प्रवाहानादित्वं चेति प्रवाहानादित्वं पुनरति चतस्रो हि गतयः असत्या विद्याया गदितुम् अनवस्था परिहृतौ मतास्तेतास्तुल्याः स्फुटमास असदधिष्ठान सरणौ। स्वरूपानादित्वं स्वपरघटने, स्वपरघटनं नाम स्वपरनिर्वाहकत्वं, स्वनिर्वाहकत्वं परनिर्वाहकत्वं। इदानीं घटभेदः गोत्रस्वरूपः, गवि घटभेदः गोत्रस्वरूपः, गोत्रे घटभेदः गोत्रस्वरूपः। स्वपरनिर्वाहकत्वं स्वपरघटने द्विवचनं स्वरूपानादित्वेन सह। स्वरूपानादित्वं स्वपरघटनं। दुर्घटनता दुर्घटत्वं प्रवाहानादित्वम् इति चतस्रः गतयः। असत्या अविद्यायाः, असत्यभूताया अविद्या तस्याः विषये गदितुम् अनवस्था परिहृतौ, अनवस्था परिहृतौ गदितुम् मतास्तेताः आगताः। एताः असदधिष्ठानसरणौ तुल्याः, शून्यवादेऽपि तुल्याः इति वदति। द्वितीयपक्षे यथा विक्षेपकरी अविद्या तथा स्वस्यापि स्वयमेव दोषो भवति स्वस्य कल्पने। एवं तत्र विक्षेपकरी न अविद्या यथा वा अविद्या दोषः भवति, कल्पनाया। एवं विक्षेपे दोषः भवति, तद्वत् स्वस्य विषयेपि स्वयमेव दोषः भवति। दोषान्तरापेक्षा तत्र नास्ति इति। अनन्तरम् अनिर्वचनीयत्व अनुपत्तिः इत्यस्ति। अनिर्वचनीयत्वञ्च किम् अभिप्रेतम्? अनिर्वचनीयत्वम् इति शब्देन भवता किम् उक्तम्? सदसद्विलक्षणत्वम् इति चेत् सदसद्विलक्षणत्वम् उक्तम्, एकल्पेन उक्तम्। अनिर्वचनीयत्वं नाम सत्त्वेन असत्त्वेन च निर्वचनं कर्तुम् अशक्यम् इत्यर्थः। तदुक्तं। सत् चेत् न बाध्येत, असत् चेत् न प्रतीयेत। एवमेव मूलमन्त्रः। सत् चेत् न बाध्येत, असत् चेत् न प्रतीयेत। परन्तु अविद्या प्रतीयते बाध्यते च। तथाविधस्य वस्तुनः प्रमाणशून्यत्वेन अनिर्वचनीयतैव स्यात्। तथाविधं केऽपि वस्तु नास्त्येव।
सतसद्भिन्नं वस्तु किञ्चित् नास्ति एव इति वदति। कथम् इति चेत् एतदुक्तं भवति, सर्वं हि वस्तुजातं प्रतीति व्यवस्थाप्यम्। तत्र चतुर्दशलक्षण्याम् अन्ते उक्तम्, यथा प्रतीतिः तथा विषयः। तत्र सर्वं वस्तुजातं प्रतीत्या व्यवस्थाप्यम्। प्रतीत्या हि वस्तूनां व्यवस्था भवति। सर्वं हि वस्तुजातं प्रतीति व्यवस्थाप्यम्। सर्वा च प्रतीतिः सदसदाकारा, सर्वा च प्रतीतिः सदसदाकारा वर्तते। किं सदाकारा भवति, असदाकारा वर्तते। सदाकारा प्रतीतेः असदाकारायाश्च प्रतीतेः सदसद्विलक्षणं विषयः इति कथं वक्तुं शक्यते? तर्हि घटप्रतीतेः पटः विषयः स्यात्, तदेव उच्यते। न हि अन्यद् भाष्यम् अन्यो विषयः अवभासनव्यवस्थाप्यत्वाद् विषयस्य इति ख्यातिविवेके उक्तमिति टीकायां लिखितम्। अन्यद् भाष्यम् अन्यो विषयः इति नास्ति। यथा ख्यायते तथा विषयः भवति। घटः इति ज्ञानं भवति, विषयः पटः इति वक्तुं शक्यते वा? शुक्लरजतस्थले भवति इति वक्तुं शक्यते, परन्तु सामान्यतः अनुभवेन किल पदार्थाः व्यवस्थाप्यन्ते। यत्र कुत्रापि शुक्लरजतस्थले भ्रान्तिर्भवति इति सर्वे लोके सर्वेपि भ्रान्ताः भवन्ति वा? नीलो घटः, पीलो घटः, सर्वत्रापि प्रतीतिव्यवस्थाप्याः पदार्थाः किल। सर्वं हि वस्तुजातं प्रतीतिव्यवस्थाप्यम्। सर्वा च प्रतीतिः सदसदाकारा, सदसदाकारायास्तु प्रतीतेः सदसद्विलक्षणं विषय इति अभ्युपगम्यमाने सर्वं सर्वप्रतीतेः विषयस्य। संवित् सिद्धौ कश्चित् श्लोकः, अयं प्रसिद्धश्लोकः अत्र उपात्तः, नासत्प्रतीतेर्बाधाच्च न सत् इत्यपि यत् न तत्, नासत्प्रतीतेर्बाधाच्च न सत् इत्यपि यत् न तत्, प्रतीतेरेव सत्किं न बाधात् नासत् कुतो जगत्। तत्र भवता किम् उच्यते? प्रतीयते अतः न असत्, बाध्यते अतः। तत्र यामुनाचार्यैः पृच्छते, प्रतीतेः असद्भिन्नम् इत्युच्यते किल, प्रतीतेः असद्भिन्नम् इत्युच्यते। तर्हि प्रतीतेः सद् भवतु, बाध्यते इत्युक्ते किल, बाध्यते इति कृत्वा असद् भवतु, बाध्यते इति कृत्वा असद् भवतु इत्युच्यते। एवमाशयः प्रतीतेः असद्भिन्नम् इत्युच्यते। भवता प्रतीतेः असद्भिन्नम् इत्युच्यते। एतैरुच्यते प्रतीयमानत्वात् सद्भवतु। बाध्यते इति कृत्वा न सत् इति भवता उक्तम्। यतः बाध्यते अतः असद् भवतु, बाध्यते इति कृत्वा असद् भवतु। असत् चेत् बाध्यते, सत् चेत् न बाध्येत, असत् चेत् न प्रतीयेत इति किल उक्तम्। एतैः विपरीततया पृच्छ्यते, यतः प्रतीयते अतः असद्भिन्नम् इत्युक्तम्, तर्हि सद्भवतु। लोके सत्सर्वं प्रतीयते किल, अतः प्रतीयमानत्वात् सद्भवतु। बाधितत्वात् सत् न इत्युक्तं भवता, तर्हि असद्भवतु। लोके असत् सर्वं बाध्यते किल, अतः सद्वा भवतु असद्वा भवतु।
अन्वयः एवं भवति कुतः इत्यस्य प्रतीतेरेव सत् किं न किमर्थं न स्यात् जगत् बाधात् असत् न कुतः बाधात् जगत् असत् न कुतः इति अन्वयः एकस्मिन् वस्तुने सत्यत्वं सत्यत्वं अस्माभिः तु आपादनमात्रं क्रियते अस्माभिः एतादृश जगत् अविद्या परिकल्पितम् इत्यादिकम् अस्माभिः न नोच्यते भवता यया युक्त्या सदस अनिर्वचनीयत्वम् उक्तं सा युक्तिः भवत्पक्ष एकान्ता नास्ति इत्येव खण्डने तात्पर्यम् अनया युक्त्या भवता सदसद्विलक्षणत्वं वक्तुं न शक्यते अनया युक्त्या सदसद्विलक्षणत्वं वक्तुं न शक्यते यतः एकस्मिन् वस्तुनि सत्यत्वम् असत्यत्वं न भवितुमर्हति तदेव हेतोः सदसद्विलक्षणत्वं भवितव्यम् तेन एवम् उच्यते सत्त्वं भवतु प्रतीतेः सत्त्वव्याप्यत्वात् सत्त्वमेव भवतु सत्त्वमेव भवतु बाधितत्वस्य असत्त्वव्याप्यत्वात् असत्त्वमेव भवतु तर्हि अद्वैतिना एवं वक्तव्यम् बाधितत्वे सति प्रतीतिविषयत्वं प्रतीयमानत्वं वर्तते इति वक्तव्यम् तत्सर्वं तत्र विचार्यते तत्सर्वम् अनन्तरं चिन्त्यते सामान्यतः सत्त्वासत्त्व न सत् नाम परमार्थवस्तु असत् नाम रजतादिकं शुक्तिरजतादिकम् इति कृत्वा अत्र विचारः क्रियते आपाद्यमानं तु सम्भवति एव सत्त्वम् असत्त्वम् उभयम् अङ्गीक्रियते विरोधो नास्ति कालभेदः सत्त्वम् असत्त्वम् उभयं जगतः अस्ति एव परन्तु तथा आपाद्यते अत्र सत्त्वं वा भवतु असत्त्वं वा भवतु इत्येव आपाद्यते पङ्क्ति तथैव अस्ति अर्थस्थितौ सत्त्वम् असत्त्वं वा स्यात् न तद्विलक्षणत्वं किं भवति प्रतीयमानत्वात् सत्त्वमेव भवतु बाधितत्वात् प्रतीयमानत्वात् सत्त्वमेव भवतु बाधितत्वात् असत्त्वमेव भवतु इति परन्तु एकः तत्र अर्थस्थितौ इति पङ्क्तिः वर्तते कश्चित् प्रश्नः भवति यदि उभयं मेलयित्वा पृच्छ्यते तर्हि अस्माभिः उत्तरं वक्तव्यं किल प्रतीयमानत्वात् सत्यमेव भवतु बाध्यमानत्वात् असत्यमेव भवतु इति भवता उच्यते तर्हि उभयं मेलयित्वा पृच्छ्यते चेत् प्रतीयमानत्वे सति बाध्यत्वं ततः अपि नास्ति असतोऽपि नास्ति तत्र असच्छब्देन शशविषाणादिकमस्ति इति चेत् तत्र रामानुजाचार्यग्रन्थस्य व्याख्यानं टीकायां कृतम् अर्थस्थितौ नाम वस्तुस्थितौ इत्यर्थः वस्तुस्थितौ तत्र सत्त्वं वा असत्त्वं वा भवेत् इत्येव अर्थः वस्तुस्थितौ सत्त्वं वा असत्त्वं वा तयोर्मध्ये एकं भवेत् इत्येव अर्थः ज्ञायते वा अतः रामानुजाचार्यग्रन्थः उपरि अस्माभिः प्रष्टुम् अवकाशं ददाति अस्माभिः प्रष्टुम् अवकाशं ददाति एव तर्हि वस्तु तैः आपाततः उक्तम् तत्र सत्त्वात् सत् चेत् न बाध्यते इत्युक्तं किल एवं युक्तिः कुतः न क्रियते इति निगमनाग्रहेण विपरीता युक्तिः कुतः न क्रियते इति प्रश्नः क्रियते प्रश्नकरणे मात्रे तत् तात्पर्यम् एतत् सर्वं तत्र विचारितमेव वर्तते व्याख्यानादिषु अथ स्यात् वस्तुस्वरूप तिरोधानकरम् आन्तरबाह्यरूप विविध अध्यास उपादानं
सदसदनिर्वचनीयम् अविद्या अज्ञानादिपदवाच्यं वस्तु याथात्म्य ज्ञान निवर्त्यं ज्ञानप्रागभावातिरेकेण भावरूपमेव किञ्चित् वस्तु प्रत्यक्ष अनुमानाभ्यां प्रतीयते। प्रत्यक्ष अनुमानाभ्यां भावरूपमेव किञ्चित् वस्तु प्रतीयते इति वदति। प्रत्यक्ष अनुमानाभ्यां भावरूपमेव किञ्चित् वस्तु प्रतीयते इति। सदसदाकारायाः प्रतीतेः तद् उक्तं किल लोके संघटः इति प्रतीतिरस्ति, शशविषाणम् असत् इति प्रतीतिरस्ति। तस्याः प्रतीतेः विषयः सदैव असदेव। लोके कोऽपि पदार्थः सदसद्विलक्षणम् इति न प्रतीयते। सदसद्विलक्षणो घटः इति प्रतीति कस्यापि नास्ति इत्यर्थः। अथ स्यात् इति प्रमाणानुपत्तिः उच्यते। अत्र अनुपत्तिषु प्रमाणानुपत्त्येव दृढानुपत्तिः, तद् कठिना च। वस्तुस्वरूपतिरोधानकरम् अविद्या नाम अत्र मूला विद्या उच्यते। तिरोधानं करोति। तत् किं करोति? आन्तरबाह्यरूप विविध अध्यास उपादानम्। आन्तर अध्यासः बाह्य अध्यासश्च भवति। तत्र अध्यास उपादानत्वमेव मिथ्या। अध्यास उपादानत्वं मिथ्यात्वम्। अध्यास उपादानत्वं मिथ्यात्वम्। अध्यासः यस्य परिणामः स पदार्थः मिथ्या। अध्यासः यस्य अध्यासः तु ब्रह्मविवर्तः। इदं जगत् ब्रह्मविवर्तः। तदेव उच्यते वस्तुस्वरूपतिरोधानकरम् आन्तरबाह्यरूप विविध अध्यास उपादानं सदसद् अनिर्वचनीयम् अविद्या अज्ञानादिपदवाच्यं वस्तु याथात्म्य ज्ञान निवर्त्यम् इति। तत्र ब्रह्म विवर्तोपादानम् अविद्या च अध्यासोपादानं साक्षात् परिणाम विपादानं सदसद् अनिर्वचनीयम्। तस्य अविद्या अज्ञानम् इत्यादि शब्दः वर्तते। तद् अज्ञानं कथं गच्छति? वस्तु याथात्म्य ज्ञान निवर्त्यम्। तद् ज्ञानप्रागभाव अतिरेकेण भावरूपमेव किञ्चित् वस्तु प्रत्यक्षानुमानाभ्यां प्रतीयते। ज्ञानप्रागभाव अतिरेकेण तत्र अज्ञानं नाम ज्ञानप्रागभावः। मम पुत्रः अज्ञानी इति कश्चित् वदति। कोऽर्थः? सः इदानीं ज्ञानप्रागभाववान् पठति। सः गुरूणां सविधे प्रेष्यते। गुरूणां सविधे पिता वदति मम पुत्रः अज्ञानी अस्ति, अतः भवतां सविधे प्रेषयामि। तस्य कोऽर्थः? ज्ञानप्रागभाववान् वर्तते। भवतां सविधे आगमने तत्र पठनेन तस्य ज्ञानवान् भविष्यति इति किल अर्थः। ज्ञानप्रागभावः अज्ञानम् इति सिद्धान्ति वदेत्। ज्ञानप्रागभाव अतिरेकेण भावरूपमेव किञ्चित् वस्तु अत्र भावरूपम् इत्युच्यते। भावरूपाज्ञानम् इत्युच्यते। भावरूपाज्ञानं नाम अस्माभिः न भवितव्यम्। अज्ञानस्य अविद्यायाः भावरूपत्वं तैः स्वीक्रियते इति तथा न भवितव्यम्। अभावभिन्नत्वम् उच्यते। वाचस्पतिमिश्रैः इदमेव उक्तम्। तत्र अभेदं न ब्रूमः भेदं व्यासेनामः इति। तद्वत् प्रकृतेऽपि भावरूप अज्ञानमिति प्रथा जाता। तैस्तु अभावभिन्नत्वम् उच्यते, भावरूपत्वं तु नोच्यते। तद्वस्तु कथं लभ्यते इति चेत् प्रत्यक्ष अनुमानाभ्यां लभ्यते। वस्तुतः आगमेनापि लभ्यते इति उच्यते। तदा सोऽपि पक्षः अग्रे खण्ड्यते। प्रत्यक्षेण अनुमानेन च प्रतीयते। तदुपहित ब्रह्मोपादानश्च अविकारे स्वप्रकाशचिन्मात्रोपशी तेनैव तिरोहितस्वरूपे प्रत्यगात्मनि अहंकार ज्ञान ज्ञेय विभागरूपः अध्यासः। तदुपहित ब्रह्मोपादानश्च किं भवति? अध्यासः कथं भवति? तद् अविद्या। अविद्योपहित ब्रह्मणा अविकारे
स्वप्रकाश चिन्मात्र उपुषी तेनैव तिरोहितस्वरूपे तेनैव अज्ञानेनैव तिरोहितस्वरूपे सति स्वरूपे प्रत्यगात्मनि तेषां पक्षे प्रत्यगात्मा इति शब्दः व्यापकं ब्रह्म वदति। अस्माकं पक्षे प्रत्यगात्म शब्दः स्वस्मै भासमानम् इत्यर्थे प्रयुज्यते। तेषां पक्षे प्रत्यगात्म शब्दः ब्रह्मपरः। प्रत्यगात्मनि व्यापकरूपे आत्मनि अहंकार ज्ञान ज्ञेय विभाग रूपः अध्यासः। अहंकार शब्देन ज्ञाता ज्ञान ज्ञेय विभाग रूपः अध्यासः भवति। अत्र किं भवति अविकारः स्वप्रकाशः प्रत्यक् ब्रह्म अविकारे स्वप्रकाश चिन्मात्र उषी प्रत्यगात्मनि इति प्रयुक्तम्। एते शब्दाः कुतः प्रयुक्ताः इति चेत् अविकारत्वात् स्वप्रकाश चिन्मात्रत्वात् प्रत्यक्त्वात् अत्र परिणामः न भवति। अत्र परिणामः कीदृशपरिणामः विकारास्पद जड पराग्रुव परिणामः न भवति। अविकारत्वात् विकारः न भवति। स्वप्रकाश चिन्मात्र वपुष्टवात् तत्र जडत्वं न भवति। प्रत्यक्त्वात् परात्वं न भवति। परात्वं न भवति। पश्यन्तु अहंकार ज्ञान ज्ञेय विभाग रूपः इत्यस्ति किल। अहंकारः नाम पराक् पदार्थः। ज्ञान ज्ञेय विभागः इत्यस्ति किल। अयं सर्वोऽपि विभागः प्रत्यगात्मनः न अविद्यायाः। तस्यैव अवस्था विशेषेण अध्यासरूपे जगति। अज्ञानस्यैव अवस्था विशेषेण अध्यासः जगति इत्युच्यते। जगत् नाम अध्यासः। अध्यासः अध्यस्तम् इति पदप्रयोगः तत्र तैः सामान्यतः क्रियते। अध्यासः अध्यस्तम् इति पदप्रयोगः तैः सामान्यतः क्रियते। कुत्रचित् अध्यस्तम् इत्युच्यते, कुत्रचित् अध्यासः इत्युच्यते। अर्थः एक एव। अध्यासः इत्युच्यते चेदपि अध्यस्तम् इत्येव अर्थः। जगत् अध्यस्तम्। अध्यासः जगत् इत्युक्तौ अध्यासः जगत् इत्युक्तौ अध्यस्तं जगत् इत्यर्थः। अध्यास शब्दः भ्रमपर्यायः। तस्यैव अवस्था विशेषेण अध्यासरूपे जगति ज्ञानबाध्य सर्प रजतादि वस्तु तज्ञानरूप अध्यासोऽपि जायते। जगति ज्ञानबाध्यः सर्पः ज्ञानबाध्यं रजतादि वस्तु तद्वत् ज्ञानबाध्यं सर्पज्ञानं ज्ञानबाध्यं रजतादि ज्ञानं तत्सर्वम् अध्यासः। अत्र स्वारस्यं वर्तते। अविद्यायाः तिरोधायकत्वं वर्तते। तिरोधानेन ब्रह्म तत्र विकारास्पदम् इव भवति। तत्र किं भवति जगत् अध्यासः इति। जगत् तावत् अवस्थाविशेषेण अत्र अवस्थाविशेषेण इत्यस्ति किल। अत्र किञ्चित् श्रूयताम्। अवस्थाविशेषेण अध्यासरूपे जगति इत्यस्ति किल। तत्र आधारत्वं नास्ति। आधारत्वं नोच्यते। अध्यासरूपं यद् जगत् तदेव अध्यासः भवति इत्यर्थः। अध्यासरूपे जगति इति तु व्यापकनिर्देशः। जगत् सर्वम् अध्यासः वर्तते। तत्र ज्ञानबाध्य सर्परजतादिकं ज्ञानबाध्य सर्परजतादि ज्ञानरूप अध्यासस्य भवति इत्युक्तौ सः जगद्रूपः अध्यासः ज्ञानबाध्य सर्परजतादि तज्ज्ञान रूप अध्यासश्च परस्परं भिन्नौ इति न मन्तव्यम्।
परस्परं भिन्नौ इति न मन्तव्यम् कृत्स्नस्य मिथ्यारूपस्य तदुपादानत्वञ्च मिथ्याभूतमेव कारणं भवितुमर्हति इति हेतुबलादवगम्यते मिथ्याभूतस्य वस्तुनः मिथ्याभूतमेव हेतुर्भवितुमर्हति अतः कृत्स्नस्य मिथ्यारूपस्य जगतः उपादानभूतं वस्तु मिथ्याभूतमेव मिथ्याभूतस्य तदुपादानत्वञ्च मिथ्याभूतमेव कारणं भवितुमर्हति इति हेतुबलादवगम्यते कार्यकारणयोः सजातीयत्वम् इति नियमः वर्तते किल अत्र कश्चित् प्रश्नः भोः इदं सर्वं मिथ्या इति केन उक्तम् जगत् अध्यस्तम् जगत् सर्वं मिथ्या इति ज्ञायते चेत् तद्धेतुभूता अविद्या मिथ्या इति वक्तुं शक्यते इदं सर्वं मिथ्या इति कथं ज्ञायते इति चेत् इदं सर्वं मिथ्येति कथं ज्ञायते इति चेत् बाध्यमानत्वादि ज्ञायते इदं सर्वं बाध्यते परन्तु व्यवहारे तु इदं सर्वं न बाध्यते किल अनन्तरं बाध्यते केचित् प्रत्ययाः तत्त्वमसि वाक्योत्थधिया बाध्यन्ते केचित् इहेव बाध्यन्ते आहत्य सर्वं बाध्यमानं मिथ्या मिथ्याभूतस्य उपादानं मिथ्यैव भवितुमर्हति इति दोषाणाम् कस्य शुक्तौ रजतत्वं भासते तिमिरेणैव भासते तिमिराख्यदोषेणैव भासते तदेव शुक्तौ रजतं भासते रजतं मिथ्या इति अस्माभिः ज्ञायते तिमिरादिदोषास्तावत् व्यावहारिकसत्यरूपाः भवन्ति तेऽपि अनन्तरं बाध्यन्ते किल आगमोत्थज्ञानेन बाध्यन्ते किल तत्र अखण्डाकार वृत्तिरूपप्रत्यक्षेण साक्षात्कारेण बाध्यन्ते किल तेऽपि परन्तु तत्र कार्यं मिथ्याभूतमिति कृत्वा तिमिरादीनां मिथ्यात्वं न तथा नोच्यते तिमिरादीनां मिथ्यात्वम् अत्र नोच्यते उपादानत्वं नास्ति तिमिरादीनाम् उपादानत्वं नास्ति उपादानत्वं तावत् अविद्याया एव तत्र सा पङ्क्तिः परिभाषायां शुक्तित्वप्रकारिका विषयावच्छिन्न चैतन्यनिष्ठा शुक्तित्वप्रकारिका विषयावच्छिन्न चैतन्यनिष्ठा शुक्तित्वप्रकारिका अनन्तरं दोषसमवहिता अनन्तरं संस्कारधर्म समुद्बोधित रजत संस्कार सदृचीना अविद्या शुक्तित्वप्रकारिका विषयावच्छिन्न चैतन्यनिष्ठा दोषसमवहिता इत्युक्तम् तत्सर्वम् इदानीम् अत्र आनेतव्यम् एतेषां मिथ्यात्वं तत्र विषयावच्छिन्न चैतन्यनिष्ठा अविद्या एव उपादानं कारणाज्ञानविषयं प्रत्यक्षं स्यादिति पङ्क्तिरस्ति तावदिति पङ्क्तिः स्यात् कारणज्ञान प्रत्यक्षं तावदिति पङ्क्तिः स्यात् अत्र स्यादिति पङ्क्तिः वर्तते कारणाज्ञानविषयं प्रत्यक्षं किं चेत् किमर्थम् इयं पङ्क्तिः प्रत्यक्ष अनुमानाभ्याम् अज्ञानं सिद्ध्यति इत्युक्तम् तत्र पृच्छ्यते कारणाज्ञानविषयकं प्रत्यक्षं किं रूपम् इति चेत् अहमज्ञः मामन्यञ्च न जानामीति अपरोक्षावभासः अहमज्ञः मामन्यञ्च न जानामीति अपरोक्षावभासः इति उच्यते अहमज्ञः मामन्यञ्च न जानामीति अपरोक्षावभासः तत्र टीका द्रष्टव्या टीकायामेव उक्तम् अहमज्ञः इत्येव अज्ञानविषयकप्रत्यक्षम् तस्य विवरणं माम् अन्यञ्च न जानामि इति अहमज्ञः इति अज्ञानस्वरूपकीर्तनम् अज्ञानस्वरूपस्य उल्लेखः मामन्यञ्च न जानामि इति आच्छादनरूपकार्यकथनम् इति लिखितम् टीकायाम् माम् अन्यञ्च न जानामि आच्छादनम्
उच्यते न जानामि इत्यनेन तत्र कारणाज्ञानविषयकम् इति लिखितम् कारणाज्ञानमिति शब्दः कुतः लिखितः इति चेत् कारणाज्ञानम् इति शब्देन कार्याज्ञानं व्यावर्त्यते तत्र आशयः जागरितावस्थायां घटाद्यवच्छिन्न अज्ञानं वर्तते अहं घटं न जानामि अहं पटं न जानामि इति केवलं तत्र अज्ञानस्य तत्र आविष्कारः नास्ति घटावच्छिन्न अज्ञानं घटविशिष्टम् अज्ञानं पटविशिष्टम् अज्ञानं तत्र प्रतीयते सुषुप्तौ तावत् अज्ञानमात्रम् अनवच्छिन्नं प्रतीयते साक्षिचैतन्येन सुषुप्तौ तु अज्ञानमस्ति एव अज्ञानम् अस्ति इति कथं ज्ञायते साक्षिचैतन्येन ज्ञायते साक्षिचैतन्यं यदि अज्ञानं तत्र सुषुप्तौ न विषयीकरोति तर्हि अज्ञानस्य सत्तैव न भवति मिथ्याभूतपदार्थानां सत्ता ज्ञानाधीना अत एव साक्षिचैतन्यं तत्र अस्ति इति स्वीक्रियते तत्र साक्षिचैतन्यमेव वक्तुं शक्यते अन्तःकरणं तु नास्ति अतः अन्तःकरणवृत्तिनिर्गमेन वृत्तिवच्छिन्नचैतन्यमस्ति तत्र वक्तुं न शक्यते अतः सौषुप्तिकं यद् अज्ञानं तत् साक्षिचैतन्येन भासते कारणाज्ञानविषयं प्रत्यक्षं तावत् अहमज्ञः मामन्यं च न जानामि इति अयं तु न ज्ञानप्रागभावविषयः अयं ज्ञानप्रागभावविषयः इति पृच्छ्यते चेत् तत्र उच्यते ज्ञानप्रागभावात्मविषयः स हि षष्ठप्रमाणगोचरः अभावश्चेत् षष्ठप्रमाणगोचरत्वं स्वीकर्तव्यम् अयं तु अहं सुखीतिवत् अपरोक्षः अवभासः तत्र परोक्ष प्रमाणानि प्रत्यक्ष व्यतिरिक्तानि तस्मात् परोक्ष प्रमाण विषय प्रागभावः न अपरोक्ष प्रमाण विषय भूतम् अज्ञानं भवितुमर्हति इत्यर्थः इति टीकायाम् उक्तम् तत्र परोक्ष प्रमाण विषयः इत्युक्तम् तत्र परोक्ष प्रमाण विषयः स हि षष्ठ प्रमाण गोचरः अयं तु अहं सुखीदिवत् अपरोक्षः इति अभावस्य प्रत्यक्षत्व अभ्युपगमेऽपि अयम् अनुभवः न आत्मनि ज्ञानाभावविषयः अभावः प्रत्यक्षः इति स्वीक्रियते अभावः प्रत्यक्षः इति स्वीक्रियते चेदपि अयम् अनुभवः ज्ञानाभावविषयकः नास्ति अभावः षष्ठप्रमाणगोचरः अभावः प्रत्यक्षः इति पक्षः स्वीक्रियते चेदपि षट्प्रमाणानि ये स्वीकुर्वन्ति ते षष्ठप्रमाणगोचरत्वं वदन्ति अभावस्य षष्ठप्रमाणगोचरत्वं सर्वे न स्वीकुर्वन्ति किल तत्पक्षे अपि प्रत्यक्षं ज्ञानाभावं न विषयीकरोति इति कुतः इति चेत् अहं घटं न जानामि इति ज्ञानाभाव अनुभवः अहम् अज्ञः इति अनुभवः अत्र प्रमाणीकृतः अहम् अज्ञः इति अनुभवकाले ज्ञानमस्ति वा न वा ज्ञानम् अस्ति ज्ञानस्य सत्त्वे ज्ञानाभावः कथं विषयः भवति अनुभववेलायामपि ज्ञानस्य विद्यमानत्वात् अविद्यमानत्वे ज्ञानं यदि अस्ति तर्हि ज्ञानाभावः नास्ति ज्ञानाभावस्य अविद्यमानत्वे ज्ञानाभावस्य अविद्यमानत्वे विषयस्य ज्ञानाभावस्य अविद्यमानत्वे ज्ञानाभावप्रतीतिः कथं भवति ज्ञायते वा प्रत्यक्षे विषयः कारणम्
अहमज्ञः आसम् इति अहमज्ञः इत्येव सुषुप्तिस्थले आसमिति इदानीं सामान्यतः अहमज्ञः इति ज्ञानं भवति तत्र प्रश्नः अहमज्ञः इति ज्ञानकाले केवलम् अज्ञः इति अहम् एतद्विषये अहमज्ञः इति तत्र अहमज्ञः इति कदा प्रतीतिर्भवति अहमज्ञः इति प्रतीतिः सुषुप्तिकाले भवति सुषुप्तिकालप्रतीतिः इदानीम् अस्माभिः वक्तुं न शक्यते इदानीम् अहमज्ञः मामन्यं च न जानामि इति भवतु सुषुप्तिकाले प्रतीतिरेव स्वीक्रियतां सौषुप्तिकं ज्ञानमेव स्वीकृत्य उच्यताम् तदानीं ज्ञानमस्ति किल ज्ञाने सति ज्ञानाभावः कथं विषयः भवितुमर्हति तदेव उपपादयति यतदुक्तं भवति इति अहमज्ञः इति अनुभवे अहमिति आत्मनः अनुभव धर्म अभावधर्मितया ज्ञानस्य प्रतियोगितया अवगतिरस्ति वा न वा अद्वैती पृच्छति अहमज्ञः इति यत् ज्ञानमस्ति तत् अहमर्थे आत्मनि ज्ञानाभावविषयकप्रत्ययः अहमर्थे आत्मनि ज्ञानाभावविषयकप्रत्ययः इति पूर्वपक्षी वदति चेत् तदानीम् अद्वैती वदति तत्र आत्मा ज्ञानाभावधर्मितया भासते वा न वा अहमज्ञः इति कश्चित् अनुभवः तस्मिन् अनुभवे अहमर्थः आत्मा अद्वैती न वदति अद्वैती स्वपूर्वपक्षिणं सिद्धान्तिनं वा सिद्धान्तिच्छायया वर्तमानं वा वदति अहमर्थस्य धर्मितया ज्ञानस्य अभावप्रतियोगितया पूर्वं तदानीम् अवगतिः अस्ति वा न वा अस्ति चेत् विरोधादेव न ज्ञानाभावानुभवसम्भवः ज्ञाने सति अहमर्थस्य अनुभवे सति ज्ञानस्य प्रतियोगितया अनुभवे सति ज्ञानसामान्याभावः कथम् अनुभवितुं शक्यते विरोधादेव न ज्ञानाभाव अनुभवसम्भवः भवद्भिः नैयायिकवासनया इदं न प्रष्टव्यं ज्ञानप्रागभावः इति किल आरब्धम् अस्ति प्रागभावस्य सामान्यधर्मावच्छिन्न प्रतियोगिताकत्वं नास्ति किल इति न चिन्तनीयम् अस्ति चेत् विरोधादेव न ज्ञानाभाव अनुभवसम्भवः नो चेत् धर्मिप्रतियोगिज्ञानसव्यपेक्षः ज्ञानाभाव अनुभवः सुतरां न सम्भवति नो चेत् नाम तत्र ज्ञानाभाव अनुभवः न सम्भवति इत्युक्तम् नो चेत् प्रतियोगित्वेन ज्ञानस्य अनुभवः नास्ति धर्मित्वेन अहमर्थस्य आत्मनः ज्ञानं नास्ति चेत् तर्हि धर्मिज्ञानं नास्ति प्रतियोगिज्ञानं नास्ति चेत् अभावानुभवः कथं सम्भवति ज्ञानाभावस्य अनुमेयत्वे अभावाख्य प्रमाणविषयत्वे च इयम् अनुपत्तिः समाना ज्ञानाभावः अनुमेयः इत्युच्यते ज्ञानाभावः प्रत्यक्षः इति पक्षे एवं ज्ञानाभावः अनुमेयः इति पक्षः स्वीक्रियते ज्ञानाभावः अनुमेयः इति पक्षे अनुपलब्धिप्रमाणविषयः इति पक्षे च इयम् अनुपत्तिः समाना धर्मिज्ञानं प्रतियोगिज्ञानं च विना अभाव अनुमितिर्वा अभावस्य उपलम्भात्मकप्रमितिर्वा न भवति अस्य अज्ञानस्य भावरूपत्वे इति पंक्तिः अस्तु इदम् अज्ञानं भावरूपमिति स्वीकुर्मः भावरूपमिति स्वीकुर्मश्चेत् धर्मिप्रतियोगिज्ञानसद्भावेऽपि विरोधः नास्ति विरोधाभावात् अयम् अनुभवः भावरूपाज्ञानविषये अभिवगन्तव्यः इदम् अज्ञानं भावरूपम् इति यद्युच्यते तर्हि धर्मिज्ञानम् अस्ति चेत् प्रतियोगिज्ञानम् अस्ति चेदपि अज्ञानस्य अनुभवः भवितुमर्हति ज्ञानस्य अनुभवे सति प्रतियोगिनः ज्ञानस्य अनुभवे सति धर्मिणः अनुभवे च सति
कथं ज्ञानं नास्ति ज्ञानाभावस्य अनुभवः भवितुमर्हति इति प्रश्नः। अयं प्रश्नः अज्ञानस्य भावरूपत्वेन भवति। अभावरूपत्वे एव भावाभावयोर्विरोधः भवति इति कृत्वा भावस्य सत्त्वे कथम् अभावस्य ज्ञानम् इति प्रश्नः भवति। धर्मिणः ज्ञानम् अहमर्थस्य आत्मनः ज्ञानम् प्रतियोगिनः ज्ञानस्य ज्ञानम् तदा सति विरोध आशंका अपि पदं ज्ञानसद्भावेऽपि तत्र प्रतियोगिनः ज्ञानमस्ति चेत् ज्ञानाभावस्य कथं ज्ञानं भवितुमर्हति उक्तं किल। इदानीं प्रतियोगिनः ज्ञानमस्ति चेदपि ज्ञानस्य ज्ञानमस्ति चेदपि अज्ञानस्य ज्ञानं भवितुमर्हति। तदेव यतः तत्र ज्ञानाज्ञानयोः प्रतियोग्यभावरूपत्वं नास्ति किल। धर्मी ज्ञानं प्रतियोगी ज्ञानं पृथक् अन्वयः क्रियते चेत् धर्मिणः धर्मिणः ज्ञानसद्भावे प्रतियोगिनः ज्ञानसद्भावेऽपि कथम् अज्ञानं कथं ज्ञातुं शक्यते इति पूर्वमुक्तम्। इदानीं ज्ञातुं शक्यते सः प्रश्नः। धर्मिणी प्रतियोगिज्ञानसद्भावे कथम् इति वस्तुतः विरोधाशङ्का केवलधर्मिज्ञानस्य अभावज्ञानस्य न भवति खलु। धर्मिणी प्रतियोगिज्ञानस्य धर्मिणी अभावज्ञानस्य तथा नास्ति। धर्मिणः ज्ञानमस्ति चेत् प्रतियोगिनः ज्ञानमस्ति चेत् यत्किञ्चित् ज्ञानमस्ति चेत् ज्ञानं नास्ति चेत् अभावज्ञानं कथं भवितुमर्हति पूर्वं पृष्टम्। इदानीं किम् उच्यते अज्ञानं तु अभावरूपं नास्ति किल विरोधः कः इति।